युक्तं महरः करः पातु मां नारसिंहः भूभृद्भुजङ्गं प्रलयरवरं प्रज्वलज्वालमालं खर्जर्जं खर्जदुर्जं खिखचखचखर्जदुर्जर्जयन्तं भूभागननुतः पातु मां नारसिंहः येन ब्रह्मर्जमानं खलु हेमां भोजां स्वराजो जगजगजटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानां खगडखगडवो भोजजातस्मां नारसिंहः शङ्खं चक्रं जजापं परशुमशनं शूलपाशाङ्कुशास्त्रं बिभ्रन्तं वज्रखेटं तुग्रविंशं ज्वालाकेशं त्रिनेत्रं ज्वलदलविभं हारकेयो पातु मां नारसिंहः पादद्वन्द्वं धरित्री कटिविपुलधरनित्यसुरगणविजयः पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलवतनं भद्रकेयूरहारं रौद्रं दंष्टाकरालं अमितगुणगणं कोटिसूर्याग्निनेत्रं गाम्भीर्यं शृङ्गलाक्षं